श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरिः ओम्। अस्य श्रीविश्वावसुनाम संवत्सरस्य उत्तरायणे शिशिरऋतौ माघमासे शुक्लपक्षे अद्य पूर्णिमायां तिथौ वासराद्वासरस्तु भानुवासरे अद्यदिवसनक्षत्रे पुष्यानक्षत्रे महानक्षत्रे श्रवणानक्षत्रे मकरस्थिते श्रीसूर्ये कर्कस्थिते चन्द्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि सत्सु प्रीतिनामयोगे भद्रानामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथे श्रियमाप्नोति वारादायुष्यवर्धनं नक्षत्राद् पापं योगाद्रोगनिवारणं करणात् कार्यसिद्ध्यं च पञ्चाङ्गफलं तम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत्। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु, सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्। स्वस्ति।